भवतां सर्वेषां स्वागतं स्वागतं स्वागतं। नमस्ते आदरणीय प्रधानाचार्य महोदय, अध्यापक गण तथा उपस्थित सभी श्रोता वर्ग का मैं अभिवादन करता हूँ। अव्यक्तं पर्युपासते सर्वजगन्य चिन्तनस्य कुटस्थलं चलं ध्रुवम्। दिवस सोमवासरा दिनांक 19 मासस्य चतुर्विंशति पुनः वदति दिवस सोमवासरा दिनांक 19 मासस्य चतुर्विंशति। संस्कृत भाषा सर्व भाषाणां जननी अस्ति। पिपासया बुभुक्षया वनं गच्छति सः वनं गच्छति। Thank you.
पुनः पुनः उत्पतति एकवारम् उत्पतति द्विवारम् उत्पतति त्रिवारम् उत्पतति पुनः पुनः उत्पतति स्वेदः जायते श्रमः जायते तस्य स्वेदः जायते श्रमः जायते किं कथयति सः किं कथयति किं कथयति सः किं कथयति आम्लं द्राक्षाफलम् आम्लं द्राक्षाफलम् आम्लं द्राक्षाफलम् आम्लं द्राक्षाफलम् इत्येवं कथयति सः पलायते इत्येवं कथयति सः पलायते इत्येवं कथयति सः पलायते। संस्कृत भाषा अस्माकं प्राचीनतमा भाषा अस्ति। सर्वे प्राचीना ग्रन्थाः चत्वारो वेदाः संस्कृत भाषायामेव सन्ति। संस्कृत भाषा भारतराष्ट्रस्य एकतः आधारः अस्ति। संस्कृत भाषायाः स्वरूपं पूर्णरूपेण वैज्ञानिक अस्ति। संस्कृत भाषा सुस्था सुबोधा सरला च अस्ति। संस्कृत भाषा अध्ययनेन उच्चारणे शुद्धता वर्धते। धन्यवाद। सरल भाषा संस्कृतं सरस भाषा संस्कृतं सरस सरल मनोज्ञ मंगल देव भाषा संस्कृतं मधुर भाषा संस्कृतं मृदुल भाषा संस्कृतं मृदुल मधुर मनोहरामृततुल्य भाषा संस्कृतम् देव भाषा संस्कृतं वेद भाषा संस्कृतं भेदभावविनाशकं खलु दिव्य भाषा संस्कृतम् अमृत भाषा संस्कृतं अतुल भाषा संस्कृतं भुवन भाषा संस्कृतं भवन भाषा संस्कृतं भरतभुवि परिलसित काव्य मनोज्ञ भाषा संस्कृतम् शस्त्र भाषा संस्कृतं शास्त्र भाषा संस्कृतं शास्त्रप्रकाश भारत राष्ट्र भाषा तंडुलम, जिसका अर्थ है कच्चे चावल। ओदनम, पके चावल। वाक्य हा माता भोजनं पाचनाय आपणान् तंडुलानि आनयति पुत्रः सुखेन सूपम ओदनम च खादति। इसका अर्थ है माँ भोजन बनाने के लिए बाजार से चावल लेकर आती है, पुत्र सुखपूर्वक दाल चावल खाता है। भारतम अस्माकं मातृभूमि वयं सर्वे भारतीयाः भ्रातरः भगिन्यः च अस्माकं मातृभूमि प्राणेभ्योऽपि प्रियतरा अस्ति। अस्या समृद्धौ विविध संस्कृतौ च अस्माकं गर्वः अस्ति। वयम् अस्याः सुयोग्याः अधिकारिणः
भवितुं सदा प्रयत्नं करिष्यामः वयं स्वमाता पित्रो शिक्षिकाणां गुरुजनानां च आदरं करिष्यामः सर्वे च शिष्टतया व्यवहारं करिष्यामः वयं स्वदेशं देशवासिनः च प्रति कृतज्ञतया वर्तितुं प्रतिज्ञां कुर्मः तेषां कल्याणे समृद्धौ च न सुखं निहितम् अस्ति. Assembly of the World Sanskrit Day. How was the assembly conducted? What is your opinion? On the scale of 0 to 10, how many points would you want to give? How many points? So please give them a round round of applause. Well done, all children, congratulations. Well, see, whenever we are learning any new language, how do we learn it? Any new language when you are learning, or for that matter, when a small baby is learning his mother tongue, how does he learn? He listens to the words being spoken by his parents, by the people around him, and first he listens, then he attempts to speak, yes or no? And then when he goes to school, he learns to read and write. That is how we learn any new language. Sanskrit is introduced in our school since last 2 years, 2-3 years. So this is exactly how you are supposed to introduce a new language in your school. As teachers, you are supposed to teach them all these Bhagavad Gita, now this song which the children have put up, the action song. That's exactly what our pre-primary teachers are doing when they are introducing English, which is a foreign language. It's not an Indian language, it's a foreign language. So we introduce rhymes, we introduce Bhagavad Gita. This is how you're supposed to make it more fun to learn the language. And teacher Rihanna has done 100% justice to this assembly today. I'm very, very impressed. Very impressed. Okay, so all the teachers, whenever you're putting up any program for the assembly, please take note of all these things so that you get 10 on 10, not from me, but from the entire school, including the students and the teachers as well. Okay, have a nice day. Thank you so much. God bless you.